संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हम चतुर्थी भक्ति के बारे में अभ्यास कर रहे थे। इस पाठ में भी चतुर्थी भक्ति के बारे में और जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। संभाषणस्य अभ्यासं कुर्मः। सिद्धाः भवन्तु। पूर्वतनपाठे वयं क्रुध्यति, कुप्यति, नमः, स्वस्ति इत्येतेषां प्रयोगे चतुर्थी विभक्तिः भवति इति ज्ञातवन्तः। इदानीं पुनरपि तेषां स्मरणं कृत्वा अग्रे गच्छामः। यथा दुष्टः सज्जनाय कुप्यति, शिवाय नमः, सरस्वत्यै नमः। इदानीं भवन्तः एतादृशानि वाक्यानि वदन्तु। भवान् वदतु। अक्षयः सन्दीपाय न कुप्यति। समीचीनम्। माता शिशवे कदापि न कुप्यति। भीमः दुर्योधनाय न कुप्यति। पुनः वदतु। भीमः दुर्योधनाय कुप्यति। उत्तमम्। प्राचार्यः छात्रेभ्यः कुप्यति। वासुदेवः विष्णुतीर्थाय कुप्यति। राघवेन्द्रः सर्वेभ्यः क्रुध्यति। क्रुध्यति। उत्तमम्। बौद्धाः बुद्धाय नमः इति वदन्ति। अश्वत्थामा कर्णाय कुप्यति। बालसुब्रह्मण्यः प्रमोदाय कुप्यति। उत्तमम्। भद्रकाल्यै नमः। प्रजाः महाराजाय कुप्यति। कुप्यन्ति। पुनः वदतु। प्रजाः महाराजाय कुप्यन्ति। मंत्री सेवकेभ्यः कुप्यति। सर्वेभ्यः सज्जनेभ्यः नमः। गीता वनितायै क्रुध्यति। उत्तमम्। अनिता सुजातायै सर्वदा क्रुध्यति। अर्चकः वासुदेवाय नमः, आदित्याय नमः, शिवाय नमः इति वदति। उत्तमम्। भिक्षुकः धनिकाय असूयति। गीता राधिकायै असूयति। भिक्षुकः धनिकाय असूयति। गीता राधिकायै असूयति। असूयते इत्यस्य प्रयोगे अपि चतुर्थी विभक्तिः भवति। धनिकाय, धनिकः प्रथमा विभक्तौ, धनिकाय। भिक्षुकः धनिकाय असूयति। गीता राधिकायै असूयति। इदानीम् अस्मिन् विषये एकम् अभ्यासं कुर्मः।
अभ्यासः अस्ति। चोरः सज्जनाः असूयति। अत्र सज्जनाः भवन्तः सज्जनेभ्यः इति परिवर्तनं कृत्वा वदन्तु। चोरः सज्जनेभ्यः असूयति। चोरः केभ्यः असूयति? राक्षसः तापसाः। तापसाः अस्ति। सज्जनाः सज्जनेभ्यः, राक्षसाः राक्षसेभ्यः। पुनः तद्वाक्यं वदन्तु। राक्षसः नकुलः सर्पाः। महिला महिलाः महिलाभ्यः। बालिकाः भिक्षुकः धनिकाः। धनिकेभ्यः। पुनः वदन्तु वाक्यम्। असूयति। इस क्रियापद के प्रयोग में भी चतुर्थी विभक्ति का प्रयोग करना चाहिए। इदानीं भवन्तः असूयति इत्यस्य उपयोगं कृत्वा वाक्यानि वदन्तु। भवान् वदतु। कैकेयी कौसल्यायै असूयति। उत्तमम्। प्रेम पुष्पायै असूयति। बालकः बालिकेभ्यः असूयति। बालिकाभ्यः। पुनः वदतु। बालकः बालिकाभ्यः असूयति। जानकी सुशीलेभ्यः असूयति। सुशीलायै। जानकी सुशीलायै असूयति। शूर्पणखा सीतायै असूयति। रावणः रामायै असूयति। रामाय। पुनः वदतु। रावणः रामाय असूयति। भवान् वदतु। वसुधा भारत्यै असूयति। पवनः वादिराजाय असूयति। वासुदेवः माधवायै असूयति। माधवाय। पुनः वदतु। वासुदेवः माधवाय असूयति। अर्जुनः कर्णाय असूयति। उत्तमम्। पार्वती रमायै असूयति। इदानीम् एकम् अभ्यासं कुर्मः। अत्र केचन शब्दाः सन्ति। का कस्यै असूयति इति पश्यामः। मोनिका स्नेहायै असूयति। बाणचिह्नम् अस्ति। भवन्तः शब्दानाम् आधारेण इदानीं का कस्यै असूयति इति वाक्यं रचयन्तु। मोनिका वदन्तु। मोनिका स्नेहायै असूयति। स्नेहा मालत्यै असूयति। मालती गंगायै असूयति। गंगा पार्वत्यै असूयति। पार्वती रामायै असूयति। रामा मोनिकायै असूयति। का कस्यै न असूयति? मोनिका राधायै न असूयति। मोनिका स्नेहायै असूयति। मोनिका कस्यै न असूयति? कस्यै असूयति? समीचीनं। भवन्तः सम्यक् ज्ञातवन्तः। दुष्टः
सज्जनाय ईर्ष्यति भीमः राघवाय ईर्ष्यति। एतानि वाक्यानि पश्यन्तु। अत्र ईर्ष्यति इत्यस्य प्रयोगे अपि चतुर्थी विभक्तिः भवति। इदानीं वयं किञ्चित् अभ्यासं कुर्मः। अत्र नामानि सन्ति। एतेषाम् आधारेण ईर्ष्यति इति प्रयोगं कृत्वा भवन्तः वाक्यानि वदन्तु। मोहनः विजयाय ईर्ष्यति। वदन्तु। यत्र बाणचिह्नं नास्ति सः न ईर्ष्यति इत्यर्थः। इदानीं कः कः न ईर्ष्यति वदन्तु। अहं नाम दर्शयामि। राजेशः, मनोजः। भवन्तः वदन्तु। मोहनः उत्तमम्। ईर्ष्यति इस क्रियापद का प्रयोग जब किया जाता है तब चतुर्थी विभक्ति का प्रयोग होता है। जैसे दुष्टः सज्जनाय ईर्ष्यति। भीमः राघवाय ईर्ष्यति। ईर्ष्यति, ईर्ष्यन्ति। दुर्जनाः सज्जनेभ्यः ईर्ष्यन्ति। ईर्ष्यन्ति बहुवचनम्। इदानीं पुनरपि एकम् अभ्यासं कुर्मः। देवाः राक्षसाः ईर्ष्यन्ति। राक्षसाः बहुवचने अस्ति। राक्षसेभ्यः इति रूपं भवति। भवन्तः इदानीं वाक्यानि वदन्तु। देवाः राक्षसेभ्यः ईर्ष्यन्ति। वदन्तु। राक्षसाः देवाः देवेभ्यः। पुनः वदन्तु। कौरवाः पाण्डवाः खलाः सज्जनाः
निर्धनाः धनिकाः धनिकेभ्यः पुनः वदन्तु इदानीं भवन्तः ईर्ष्यति ईर्ष्यन्ति अनयोः उपयोगं कृत्वा वाक्यानि वदन्तु। भवान् वदतु। वायुपुत्रः रावणाय ईर्ष्यति। उत्तमम्। पार्वती रमायै ईर्ष्यति। मीरा रेखायै ईर्ष्यति। विनायकः कुमाराय ईर्ष्यति। उत्तमम्। लता पुष्पायै ईर्ष्यति। पाण्डवाः कौरवेभ्यः न ईर्ष्यति। न ईर्ष्यन्ति पुनः वदतु। पाण्डवाः कौरवेभ्यः न ईर्ष्यन्ति। शकुनिः पाण्डवेभ्यः ईर्ष्यति। आङ्ग्लजनाः भारतीयेभ्यः ईर्ष्यन्ति। छात्राः छात्राभ्यः ईर्ष्यन्ति। सन्तोषः विनयाय ईर्ष्यति। कृष्णः अर्जुनाय न ईर्ष्यति। कृत्तिका निर्मलाय ईर्ष्यति। निर्मलायै कृत्तिका निर्मलायै ईर्ष्यति। वृद्धाः शिशुभ्यः ईर्ष्यन्ति। सुब्रह्मण्यः गोपालाय ईर्ष्यति। भारतीयः विदेशीयेभ्यः न ईर्ष्यन्ति। भारतीयाः पुनः वदतु। भारतीयाः विदेशीयेभ्यः न ईर्ष्यन्ति। पामराः पण्डितेभ्यः ईर्ष्यन्ति। पामराः पण्डितेभ्यः ईर्ष्यन्ति। पामराः पण्डितेभ्यः ईर्ष्यन्ति। अहं घटीम् आनीतवती। घटी सम्यक् अस्ति वा? सुन्दरी घटी अस्ति। अहम् अनुजाय घटीम् आनीतवती। अहम् अनुजाय घटीम् आनीतवती। लेखनीं क्रीतवती। लेखनीं पुत्र्यै क्रीतवती। लेखनीं पुत्र्यै क्रीतवती। अहम् अङ्कनीम् आनीतवती। अहं रमेशाय अङ्कनीम् आनीतवती। अहं रमेशाय अङ्कनीम् आनीतवती। माता पुत्राय वस्त्रम् आनयति। माता पुत्राय वस्त्रम् आनयति। पिता मुकुन्दाय पेटिकां क्रीणाति। अत्र एतादृशवाक्येषु अपि चतुर्थी विभक्तिः भवति। पिता मात्रे आभूषणानि नयति। अहं रमेशाय लेखनीं क्रीणामि। तदर्थं क्रीणामि। तदर्थं नयति। एतादृशेषु संदर्भेषु चतुर्थी विभक्तिः भवति। इसको तादर्थ्य चतुर्थी कहते हैं। तदर्थ उसके लिए इस अर्थ में इधर चतुर्थी विभक्ति का प्रयोग है। वयम् इदानीम् एकं सुभाषितं शृणुमः। अधमाः धनमिच्छन्ति धनं मानं च मध्यमाः उत्तमाः मानमिच्छन्ति मानो हि महतां धनं मानो हि महतां धनम् अधमाः धनमिच्छन्ति धनं मानं च मध्यमाः
उत्तमाः मानमिच्छन्ति मानो हि महतां धनम् मानो हि महतां धनम्। इदानीं यत् सुभाषितं श्रुतवन्तः तस्य तात्पर्यम् एवमस्ति। अनुत्तमाः जनाः जीवने केवलं धनम् एव इच्छन्ति। धनसम्पादनम् एव तेषां जीवनस्य लक्ष्यं भवति। एतादृशानां जीवनं श्लाघ्यं न भवति। मध्यमाः जनाः धनं मानं च इच्छन्ति। ते धनेन सह मानमपि इच्छन्ति इत्यतः तेषां जीवनं निन्द्यं न भवति चेदपि अतिप्रशस्तं न। सत्पुरुषाः मानमेव इच्छन्ति। ते धनं तृणसमानं भावयन्ति, मानमेव धनं भावयन्ति। अतः तेषां मानधनानां जीवनम् एव उत्कृष्टम्। इस सुभाषित का अर्थ, अधम लोग सिर्फ पैसे चाहते हैं, मध्यम लोग पैसे भी चाहते हैं और साथ ही साथ मान या गौरव भी चाहते हैं, लेकिन महापुरुष मान ही चाहते हैं क्योंकि मान ही उनका धन है। इदानीम् एकां कथां कथयामि, सावधानं शृण्वन्तु। एकदा बहिः गतः श्रीमन्नारायणः वैकुण्ठम् आगतवान्। स्वभवनं प्रविष्टवान्। तत्र पादुके शयनप्रकोष्ठे विसृज्य सः शेषशयने शयनं कृतवान्। निद्रामग्नः च अभवत्। तदा तत्र स्थितः श्रीमन्नारायणस्य किरीटः पादुके उद्दिश्य अवदत्, हे पादुके, भवत्योः परिज्ञानमस्ति किम्? सर्वेषु अशुचि प्रदेशेषु अटित्वा शयनप्रकोष्ठस्य अन्तः आगमनम् उचितं वा? इतः निर्गम्यताम् इति। तदा पादुकाभ्याम् उक्तम्, हे शिरोभूषण, आवां स्वयं अत्र न आगते, श्रीमन्नारायणेन एव अत्र आनीते। भवतः किमर्थं क्रोधः इति। तदा किरीटस्य क्रोधः इतोपि अधिकः जातः। तदा किरीटः नारायणस्य पादमूले स्थिताभ्यां भवद्भ्यां भगवतः शिरसि विराजमानस्य श्रेष्ठस्य मम प्रतिवचनं दीयते वा? कियत् धार्ष्ट्यं भवत्योः इति अगर्जत्। तदा पादुकाभ्याम् उक्तम्, हे शिरोभूषण, यद्यपि नारायणस्य पादमूले आवां भवावः, तथापि चरणसेवकानां जीवनम् एव धन्यम् इति सर्वैः विदितमेव इति। तयोः सम्भाषणं श्रुत्वा शङ्ख चक्र गदादयः सर्वे अपि पादुके निन्दन्तः किरीटस्य समर्थनं कृतवन्तः। तदा पादुके दुःखिते जाते। अतः ताभ्यां द्वाभ्याम् अपि भगवतः नारायणस्य प्रार्थना कृता, भगवन्, भवता एव आवाम् अत्र आनीते, तथापि इदानीम् ईदृशं निन्दनवचनम् उचितं वा इति। नारायणः पादुके दृष्ट्वा दीर्घं निश्वस्य किरीटम् उद्दिश्य एवम् अवदत्, हे किरीट, भवान् मम प्रिय पादुकयोः उपहासं कृतवान्। अतः रामावतारकाले 14 वर्षाणि यावत् भवान् पादुकयोः उपरि एव तिष्ठतु। तदा शङ्खचक्राभ्याम् अपि भरतशत्रुघ्नरूपेण 14 वर्षाणि यावत् तयोः सेवनं करणीयम् इति। तदनुसारं भरतः त्रेतायुगे रामस्य पादुके सिंहासने स्थापितवान्। 14 वर्षाणि यावत्
शत्रुघ्नेन सह तयोः सेवां कृतवान्। ततः भगवन्नारायणस्य शिरसि विराजमानस्य किरीटस्य अहङ्कारः अपगतः अभवत्। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।